तिरुपतौ अद्य श्रीवेङ्कटेश्वरमन्दिरे पूजनं कर्तुं सिद्धः प्रधानमन्त्री नरेन्द्र मोदी। तेलंगाना निर्वाचन प्रचारक्रमे हैदराबादे प्रदर्शनपरः कार्यक्रमः। अद्य प्रधानमन्त्रिणः अमीरपेट गुरुद्वारे शिरोनमनपुरस्सरं दीपोत्सव कार्यक्रमे अपि सम्मिलितः भवेत् प्रधानमन्त्री। तेलंगाना निर्वाचन प्रचारक्रमस्य अन्तिमचरणं साम्प्रतम्। अद्य अमितशाहं जेपी नड्डा इत्येतं च समेत्य अनेके नेतारः कुर्युः प्रचारकार्यम्। मल्लिकार्जुन खड़गे राहुलादीन् समेत्य केसीआर ओवैसी इत्येताभ्याम् अपि प्रचारकार्ये स्वस्वसामर्थ्यं स्यात् दर्शितम्। सिल्क्यारा सुरंगायाः ऊर्ध्वं लम्बमानं खननकार्यं जायमानं। श्रमिकैः सह परिजनानां संवादाय निर्मिता विशिष्टा प्रणालिका व्यवस्था। सर्वे श्रमिकाः तावत् सुरक्षिताः। इस्राएल हमास इत्येतयोः संघर्षविरामावधेः तृतीये दिवसे 17 बन्धकाः जाताः मुक्ताः। नेतन्याहू इत्यसौ उक्तवान् समेषां बन्धकानां प्रत्यावर्तनं तदीयं प्रथमं लक्ष्यम्। बाइडेन् इत्येतेन सह अपि जातः तदीयः संवादः। गुरुनानकदेव सम्बद्धः प्रकाशोत्सवः अद्यैव विशिष्टे कार्तिकपूर्णिमावसरे वाराणस्याम् आचर्येत गंगातटे देवदीपावली। अथ क्रीडावार्तासु क्रिकेट क्रीडायाः 20-20 श्रृङ्खलायाः द्वितीयस्पर्धायां भारतीयदलेन ऑस्ट्रेलियादलं 44 धावनाङ्कैः पराजितम्। श्रृङ्खलायां साम्प्रतं भारतं स्पर्धाद्वयं विजित्य अग्रेसरम्। अभिवादे, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। तिरुपतौ अद्य श्रीवेङ्कटेश्वरमन्दिरे पूजनं कर्तुं प्रधानमन्त्री सिद्धः अस्ति। मन्दिरप्रशासनस्य आचार्यः वैदिकविधिना परम्परागतरूपेण पूजार्चनं कारयिष्यति। अवधेयास्पदमस्ति यत् चतुर्थवारं प्रधानमन्त्री भगवतः वेङ्कटेश्वरस्य दर्शनार्थं तिरुपतौ उपस्थितः भवेत्। 14,200तमवर्षानन्तरं प्रधानमन्त्री नरेन्द्र मोदी अधुना यावत् वारत्रयम् अक्टोबर् मासस्य 15,200तमे वर्षे, जनवरी मासे 17,200तमे वर्षे, जून मासे 19,200तमे वर्षे भगवतः वेङ्कटेश्वरस्य दर्शनार्थं तिरुपति तिरुमला देवस्थाने प्रधानमन्त्री आगतः आसीत्। तेलंगाना राज्ये विधानसभा निर्वाचनगता प्रचार प्रक्रिया अनारतं द्रुततरं जायमाना अस्ति। प्रधानमन्त्री नरेन्द्र मोदी तावत् ह्यः तत्र निर्वाचनगतं जनसभाद्वयं सम्बोधितवान्। निर्मल इत्यत्र जनसभां सम्बोधयन् असौ आरोपितवान् यत् केसीआर इत्येतेन तेलंगाना राज्ये विकासं समृद्धिं च सुनिश्चेतुं तावन्तः अपि विशेषप्रयासाः न कृताः। तेन तुष्टीकरणपरां नीतिम् आधृत्य अपि विपक्षिदलं विशेषतः प्रहृतम्। प्रधानमन्त्री नरेन्द्र मोदी तेलंगाना राज्यस्य राजधान्यां हैदराबादे कान्हा शान्तिवनम् इत्यत्र आयोजिते कार्यक्रमे उपस्थितः जातः। श्रीरामचन्द्राभियानस्य कान्हा शान्तिवनस्य उद्देश्यं योगध्यानादीनां प्राचीनभारतीयपरम्पराणाम् आधुनिकजगति अधिकस्वीकृतस्वरूपे समानयनम् इति अस्ति। श्रीरामचन्द्राभियानस्य स्थापकं बाबूजी इत्येवम् अधिकप्रसिद्धं शाहजहाँपुरस्य रामचन्द्रजी महाराजं संस्मरन् प्रधानमन्त्री तदीयां सपादैकशततमीं जन्मजयन्तीं हि आलक्ष्य रामचन्द्रजी महाराजस्य जन्मदिवसीये अवसरे प्रधानमन्त्रिणा स्वयं तत्सम्बद्धा स्मारकपट्टिका एका विमोचिता। प्रधानमन्त्री एतस्मिन् अवसरे कान्हा शान्तिवनम् इत्यस्य प्रतिकोणं भ्रमणं कृतवान्। अथ तत्र परिसरे पादपान् अपि रोपितवान्। प्रधानमन्त्री भारतं हि जगतः मित्रम् इत्येवं प्रतिपादितवान्। तेन उक्तं यत् यदा विश्वं कोरोना संकटे आसीत् अस्तव्यस्तं तदा भारतमेव अग्रे आगत्य समेषां यथासम्भवं विशेषसाहाय्यं सर्वम् अनुष्ठितवान्।
एतदतिरिच्य प्रधानमन्त्रिणा एतदपि उक्तं यत् अस्मदीयराष्ट्रे दासत्वकाले चेतनायाः नाशस्य प्रयासः जातः, यस्मिन् अनेकानि रिक्तानि लोकप्रियाणि सम्बद्धानि परम्परादीनि च पृष्ठत्वं प्रापितानि अपि इति। परन्तु स्वातन्त्र्यस्य अमृतकालखण्डे नवा दिशा अवश्यं हि लब्धा अस्ति इति तस्य प्रतिपादनम्। इतिहास साक्षी है कि जब जब जहां जहां गुलामी आई, वहां सबसे पहले उस समाज की असली ताकत पर चोट की गई, उसके चेतना तत्व को तहस नहस करने का प्रयास हुआ, उसके चैतन्य को नष्ट करने के लिए उससे जुड़े सभी मानबिंदुओं को खत्म करना ये प्रवृत्ति रही। भारत को गुलाम बनाने वालों ने भी हमारी असली ताकत, ज्ञान, ध्यान, योग, आयुर्वेद, ऐसी कई महत्वपूर्ण परंपराएं थी, उसी पर हमला बोला था और इसका देश को बहुत नुकसान उठाना पड़ा। लेकिन अब समय बदल रहा है और भारत भी बदल रहा है। संस्कृति विषये वैशिष्ट्यं प्रतिपादयन् प्रधानमन्त्री उक्तवान् यत् विकसितभारतस्य कृते युवानः, महिलाः, किं वा श्रमशक्तिः, उद्यमशक्तिः च अमृतस्तम्भाः सन्ति इति। एतेषां वर्गाणां शक्तीकरणम्, अवसरप्रापणं च एतस्य समयविशेषस्य आवश्यकता मात्रमस्ति इत्यपि सः निरूपितवान्। उत्तरकाश्यां सिल्क्यारा सुरङ्गसाहाय्यकार्यं तीव्रीभूतमस्ति। सूचनानुसारम् ऑगर इति यन्त्रातिरिक्तेषु अन्यविकल्पेषु अपि कार्यं प्रचलति। लम्बवत् खननं तत्र जायमानमस्ति, तच्च आगामिदिनद्वये सम्पन्नं भवेत्। तत्र क्षैतिजं खननम् अपि क्रियते। ऑगर इत्येष यन्त्रविशेषः अपि तत्र पुनः आरब्धः। तावत् सर्वाणि आवश्यकानि साधनानि प्राप्य सर्वं कार्यं तत्र सुचारुतया साहाय्योद्धारसम्बद्धं प्रचलति। हमारा 13.09 मीटर अंदर बचा हुआ था। बाकी कल रात से जैसे आपको बताया कि लगातार चल रहा है, तो जो 13.09 है उसके लिए हो सकता है संभवतः, अब कोई समय सीमा तो आप लोग समझ गए हैं इतने टाइम में कि एक बार कहीं पर भी कोई भी हर्डल अनएक्सपेक्टेड जो 1% भी जिसके चांस है, कई बार वो स्थितियां भी हमें सामना करना पड़ रहा है। तो टेकिंग द प्रिकॉशनरी मेजर सारे के सारे लोग काम कर रहे हैं और संभवतः अगले कुछ घंटे, मतलब कल तक वो हो जानी चाहिए। उम्मीद है लेट नाइट, अर्ली विंग आवर्स या कल सुबह। उसके बाद में जो आगे का काम रहेगा, जैसे ये सारा का सारा कटिंग हो जाएगा, तो जैसा आप लोगों को अवगत कराया गया था कि बाकी सारी ऑप्शंस में काम शुरू कर दी गई हैं। तत्रैव प्राविधिक मार्ग परिवहन विभागस्य अतिरिक्त सचिवः संसूचितवान् यत् ऊर्ध्वाधर खननस्य कार्यम् अधुना यावत् सम्यक् प्रचलति। अथ च 15 मीटर मितं खननम् अभवत्। आहत्य 86 मीटर मितं यावत् खननं करणीयमस्ति, यद्धि आगामि दिनद्वये सम्पन्नं भवेत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः द्विदिवसीययात्रायै ओडिशा राज्ये भवेत्। राष्ट्रपतिः अद्य पारादीप जलपोताश्रय प्राधिकरणेन आयोजिते बोईता वन्दना समारोहे भागं गृह्णीयात्। आभासीयमाध्यमेन मल्टी मॉडल लॉजिस्टिक पार्क इत्यस्य उद्यानस्य अपि उद्घाटनमसौ तत्र कुर्यात्। सा नूतनजलाशयस्य, जलशोधनसंयन्त्रस्य, जलपोतयातायातप्रबन्धनस्य, सूचनाप्रणाल्याः च आधारशिलामपि तत्र स्थापयेत्। ह्यः सम्पूर्णे देशे संविधानदिवसः आचरितं गतः। संविधानदिवसावसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः उच्चतमन्यायालये संविधाननिर्मातुः डॉक्टर भीमरावाम्बेडकरस्य प्रतिमायाः अनावरणं कृतवती। मुख्यन्यायाधीशः DY चन्द्रचूडस्य उपक्रमेण विधिविज्ञस्य डॉक्टर अम्बेडकरस्य प्रतिमायाः अनावरणं जातम्।
एकोनपञ्चाशदधिक-एकोनविंशतिशततमाब्दस्य नवम्बर् मासस्य षड्विंशतितमः दिनाङ्कः स्वतन्त्रभारतस्य इतिहासे एकः अतीव महत्त्वपूर्णः ऐतिहासिकः दिवसः च आसीत् इति उल्लेखनीयमेव। तस्मिन्नेव दिने संविधानं सम्पूर्णतः निर्मितम् अभवत्, अथ ससमयं ततः अनन्तरमेतत् सर्वं सर्वेभ्यः स्वीकृतम् अभवत्। एतस्य दिवसस्य स्मृतौ प्रतिवर्षं नवम्बर् मासस्य षड्विंशतितमे दिनाङ्के संविधानदिवसः आचर्यते इति विदितवेदितव्यानां सुविदितमेव। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः उच्चतमन्यायालये एकस्मिन् कार्यक्रमविशेषे भागं गृहीतवती। कार्यक्रमे राष्ट्रपतिना उच्चतमन्यायालयस्य वार्षिकवृत्तमपि प्रस्तुतं। सममेव सा उच्चतमन्यायालयस्य ई-पहल इत्यस्य शुभारम्भम् अथ वर्चुअल जस्टिस क्लॉक हिंदी ESCR फास्टर वर्जन 2.0 इत्येतयोः च लोकार्पणं कृतवती। कार्यक्रमे राष्ट्रपतिना उक्तं यत् संविधानं सा आधारशिला अस्ति यस्यां भारतम् आस्थितम् अस्ति इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः उक्तवती यत् लिङ्गजात्यादिविभिन्नतासु सत्सु अपि प्रत्येकं नागरिकम् अधिकं शक्तं कर्तुं सर्वे प्रयासाः विहिताः एव। तया विशेषतः नारीशक्तेः अपि चर्चा कृता, अथ उक्तं यत् उच्चेषु पदेषु अपि अधुना महिलाः सुशोभन्ते इति। उपराष्ट्रपतिः जगदीप धनखडः अद्य मुम्बईनगरं प्रति गच्छेत्। उपराष्ट्रपतिः श्रीमद् राजचन्द्रजी जयन्ती परे आत्मकल्याणदिवससमारोहे मुख्यातिथिरूपेण भागग्रहणं कुर्यात्। एतस्मिन् अवसरे उपराष्ट्रपतिः श्रीमद् राजचन्द्रजी इत्यस्य भित्तिचित्रस्य अनावरणमपि कुर्यात्। दिल्ली शिक्षा निदेशालयः, दिल्ली क्षेत्रीया संस्कृतभारती च इत्येतयोः संयुक्ततत्त्वावधानेन आयोजितस्य 5 दिवसीय शिक्षकप्रशिक्षणकार्यशालायाः समापनम् अभवत्। एषा कार्यशाला दिल्लीवर्तीनां 3 जनपदानाम् आसीत्। कार्यशाला एषा नवम्बर् मासस्य 20 दिनाङ्कात् 24 दिनाङ्कं यावत् 6 स्थानेषु आयोजिता अभवत्, यत्र प्रथमे चरणे 600 शिक्षकाः भागम् अवहन्। एतस्यां हि कार्यशालायां दिल्ली शिक्षा निदेशालयस्य निदेशकः हिमांशुगुप्तः मुख्यातिथिरूपेण समुपस्थितः सन् स्वकीये उद्बोधने संस्कृतशिक्षकाणां विद्यालये समाजे च का भूमिका इति विषये शिक्षकान् प्रबोधितवान्। तेन दिल्ल्यां संस्कृतविकासाय सम्पादनीयानां कार्याणां प्रयोजना अपि प्रस्तुता। ध्यातव्यमस्ति यत् दिल्ल्यां 63 संस्कृतशिक्षकाः सन्ति। एतेषां समेषां शिक्षकाणां प्रशिक्षणं दिल्ली शिक्षा निदेशालयः दिल्ली क्षेत्रीयायाः संस्कृतभारत्याः सहयोगेन जनवरी मासं यावत् कारयिष्यति। ऐसा माहौल स्कूल में बनाना है। अगर 4 बच्चे भी ऐसे इकट्ठे हो जाते हैं तो वो अपने 4 बच्चे और 4 को इकट्ठा करेंगे, 16 को इकट्ठा करेंगे। तो ज़रूरत है कि हम स्कूल के अंदर ऐसा वातावरण बनाएं कि वो बच्चे संस्कृत में बात करें, क्योंकि संस्कृत हमारी संस्कृति भी है और संस्कृत एक हमारी ऐसी भाषा है जो हमें संस्कारित करती है। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।